ओम श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्ष। हरि ओम। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं करतासि। त्वमेव केवलं धरतासि। त्वमेव केवलं हरतासि। त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि। त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते। सर्वं जगदिदं त्वत्तस्तिष्ठति। सर्वं जगदिदं त्वयि लयमेष्यति। सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः। त्वं चत्वारि वाक्पदानि। त्वं गुणत्रयातीतः। त्वमवस्थात्रयातीतः। त्वं देहत्रयातीतः। त्वं कालत्रयातीतः। त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः संधानं संहिता संधिः। सैषा गणेशविद्या गणकऋषिः निच्रिद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीधूमावती स्तोत्र। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ति। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी
कालिका पातु युष्मान् बद्धा खट्वाङ्गकोटौ कपिलवरजटा मण्डलं पद्मयोनिः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरशिरसि रश्शेखरं तार्क्ष्यपक्षैः पूर्णं रक्तेः सुराणां यममहिषमः शृङ्गमादाय पाणौ पायाद्वोन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्यां चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्कातमुग्रं कुरवाणी प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गी नित्यं नित्यप्रतक्तां डमरुडिमडिमां स्फारयन्तीं मुखाब्जं पायान्नश्चण्डिकेयं झझम झम झम जल्पमाना भ्रमन्ति टन् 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 टटण्टार्णवक्रटटमटमा नाटघण्टां वहन्ति स्वे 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 स्वारकारा टकटकितहसा नादसङ्घट्टभीमा लोलं मुण्डाग्रमाला लह लह हललः लोललोलाग्रवाचं चरवन्ति चण्डमुण्डं मटमटमटिते चर्यशन्ति पुनातु वामे कर्णे मृगाङ्कं पलय परिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटा जोटके मुण्डमालं स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ति मम हरतु भयं भद्रदा भद्रकाली तैलाभ्यक्तैकवेणी त्रिपुमय विलसत् कर्णिकाक्रान्तकर्णां लौहेनैकेन कृत्वा चरणनलिनका मात्मनः पादशोभां दिग्वासारासभेन ग्रसितजगदिदं मायया कर्णपूरा वर्षिण्यातिप्रबद्धा ध्वजवितभुजा सासि देवि त्वमेव सङ्ग्रामे हेति कृत्वा सरुधिरदशदैर्भ्यदभटानां शिरोभिर्मालामाबद्ध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा दृष्टा भूतप्रभूतेः पृथुरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरिधर सदा ताम्रनेत्रा निशायां दष्ट्रारौद्रे मुखेऽस्मिस्तव वसति जगद्देवि सर्वं क्षणार्धात् संसारस्यान्तकाले नररुधिवर्षा सम्प्लवे भूमधूम्रे काली कापालिकी सा शवशयनतरा योगिनी योगमुद्रा रक्तारुद्धिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा धूमावत्यष्टकं पुण्यं सर्वापदविनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छितां महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत् देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले सर्वशान्तिर्भवेद्देवी
ह्यन्ते निर्वाणतां व्रजे। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं करतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीधूमावती स्तोत्र प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ति मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ति सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटा मण्डलं पद्मयोनेः कृत्वा दैत्योत्पातनाशनं
उत्तमाङ्गैः स्रजमुरशिरसि रश्शेखरं तार्क्ष्यपक्षैः पूर्णं रक्तेः सुराणां यममहिषमः शृङ्गमादाय पाणौ पायाद्वोन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्यां चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्कातमुग्रं कुरवाणी प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गी नित्यं नित्यप्रतक्तां डमरुडिमडिमां स्फारयन्तीं मुखाब्जं पायान्नश्चण्डिकेयं झझम झम झम जल्पमाना भ्रमन्ति टन् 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 टटण्टार्णवक्रटटमटमा नाटघण्टां वहन्ति स्वे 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 स्वारकारा टकटकितहसा नादसङ्घट्टभीमा लोलं मुण्डाग्रमाला लह लह हललः लोललोलाग्रवाचं चरवन्ति चण्डमुण्डं मटमटमटिते चर्यशन्ति पुनातु वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटा जोटके मुण्डमालं स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ति मम हरतु भयं भद्रदा भद्रकाली तैलाभ्यक्तैकवेणी त्रिपुमय विलसत् कर्णिकाक्रान्तकर्णां लौहेनैकेन कृत्वा चरणनलिनका मात्मनः पादशोभां दिग्वासारासभेन ग्रसितजगदिदं मायया कर्णपूरा वर्षिण्यातिप्रबद्धा ध्वजवितर्पभुजा सासि देवि त्वमेव सङ्ग्रामे हेति कृत्वा सरुधिरदशदैर्व्यदभटानां शिरोभिर्मालामाबद्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा दृष्टा भूतप्रभूतेः पृथुरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरिधर सदा ताम्रनेत्रा निशायां दष्ट्रारौद्रे मुखेऽस्मिस्तव वसति जगद्देवि सर्वं क्षणार्धात् संसारस्यान्तकाले नररुधिवर्षा सम्प्लवे भूमधूम्रे काली कापालिकी सा शवशयनतरा योगिनी योगमुद्रा रक्तारुद्धिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा धूमावत्यष्टकं पुण्यं सर्वापदविनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छितां महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत् देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः दूराद्दूरतरं यान्ति किं पुनरमानुषादयः स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले सर्वशान्तिर्भवेद्देवी यन्ते निर्वाणतां व्रजे हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं करतासि
त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्रिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीधूमावती स्तोत्र प्रातर्यास्यात् कुमारी कुसुमकलिकया जापमालां जपन्ति मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान् बद्धा खट्वाङ्गकोटौ कपिलवरजटा मण्डलं पद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरशिरसि रश्शेखरं तार्क्ष्यपक्षैः पूर्णं रक्तेः सुराणां यममहिषमः शृङ्गमादाय पाणौ
पायाद्वोन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्यां चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्कातमुग्रं कुरवाणी प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गी नित्यं नित्यप्रतक्तां डमरुडिमडिमां स्फारयन्तीं मुखाब्जं पायान्नश्चण्डिकेयं झझम झम झमा जल्पमाना भ्रमन्ति टन् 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 टटन्टार्णक्रटटमटमा नाटघण्टां वहन्ति स्वे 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 स्वारकारा टकटकितहसा नादसङ्घट्टभीमा लोलं मुण्डाग्रमाला लह लह हललः लोललोलाग्रवाचं चरवन्ति चण्डमुण्डं मटमटमटिते चर्यशन्ति पुनातु वामे कर्णे मृगाङ्कं पलयपरिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटा जोटके मुण्डमालं स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ति मम हरतु भयं भद्रदा भद्रकाली तैलाभ्यक्तैकवेणी त्रिपुमय विलसत् कर्णिकाक्रान्तकर्णां लौहेनैकेन कृत्वा चरणनलिनका मात्मनः पादशोभां दिग्वासारासभेन ग्रसितजगदिदं मायया कर्णपूरा वर्षिण्यातिप्रबद्धा ध्वजवितर्पभुजा सासि देवि त्वमेव सङ्ग्रामे हेति कृत्वे सरुधिरदशदैर्व्यदभटानां शिरोभिर्मालामाबद्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा दृष्टा भूतप्रभूतेः पृथुरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरिधर सदा ताम्रनेत्रा निशायां दष्ट्रारौद्रे मुखेऽस्मिस्तव वसति जगद्देवि सर्वं क्षणार्धात् संसारस्यान्तकाले नररुधिवर्षा सम्प्लवे भूमधूम्रे काली कापालिकी सा शवशयनतरा योगिनी योगमुद्रा रक्तारुद्धिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा धूमावत्यष्टकं पुण्यं सर्वापदविनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छितां महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत् देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले सर्वशान्तिर्भवेद्देवी यन्ते निर्वाणतां व्रजे हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं करतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि
सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात अवोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः संधानम् संहिता संधिः सैषा गणेशविद्या गणकऋषिः निच्रिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीधूमावती स्तोत्र प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ति मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटा मण्डलं पद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरशिरसि रश्शेखरं तार्क्ष्यपक्षैः पूर्णं रक्तेः सुराणां यममहिषमः शृङ्गमादाय पाणौ पायाद्वोन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्यां चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्कातमुग्रं
कुरवाणी प्रेतमध्ये कः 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 हास्यमुग्रं कृशांगी नित्यं नित्यप्रतक्तां डमरुडिमडिमां स्फारयन्तीं मुखाब्जं पायान्नश्चण्डिकेयं झझम झम झमा जल्पमाना भ्रमन्ति टन् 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 टटन्टार्णवक्रटटमटमा नाटघण्टां वहन्ति स्वे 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 स्वारकारा टकटकितहसा नादसङ्घट्टभीमा लोलं मुण्डाग्रमाला लह लह हललः लोललोलाग्रवाचं चरवन्ति चण्डमुण्डं मटमटमटिते चर्यशन्ति पुनातु वामे कर्णे मृगाङ्कं पलय परिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटा जोटके मुण्डमालं स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ति मम हरतु भयं भद्रदा भद्रकाली तैलाभ्यक्तैकवेणी त्रिपुमय विलसत् कर्णिकाक्रान्तकर्णां लौहेनैकेन कृत्वा चरणनलिनका मात्मनः पादशोभां दिग्वासारासभेन ग्रसितजगदिदं मायया कर्णपूरा वर्षिण्यातिप्रबद्धा ध्वजवितभुजा सासि देवि त्वमेव सङ्ग्रामे हेति कृत्वा सरुधिरदशदैर्भ्यदभटानां शिरोभिर्मालामाबद्ध्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा दृष्टा भूतप्रभूतेः पृथुरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरिधर सदा ताम्रनेत्रा निशायां दष्ट्रारौद्रे मुखेऽस्मिस्तव वसति जगद्देवि सर्वं क्षणार्धात् संसारस्यान्तकाले नररुधिवर्षा सम्प्लवे भूमधूम्रे काली कापालिकी सा शवशयनतरा योगिनी योगमुद्रा रक्तारुद्धिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा धूमावत्यष्टकं पुण्यं सर्वापदविनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छितां महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत् देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले सर्वशान्तिर्भवेद्देवी यन्ते निर्वाणतां व्रजे हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं करतासि त्वमेव केवलं धरतासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तातम्
अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वमवाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौ मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्रिद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्रीधूमावती स्तोत्र प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमालां जपन्ति मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा खट्वाङ्गकोटौ कपिलवरजटा मण्डलं पद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरशिरसि रश्शेखरं तार्क्ष्यपक्षैः पूर्णं रक्तेः सुराणां यममहिषमः शृङ्गमादाय पाणौ पायाद्वोन्द्यमानः प्रलयमुदितया भैरवः कालरात्र्यां चरवन्तीमस्थिखण्डं प्रकटकटकटा शब्दसङ्कातमुग्रं कुरवाणी प्रेतमध्ये कः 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 हास्यमुग्रं कृशाङ्गी नित्यं नित्यप्रतक्तां डमरुडिमडिमां स्फारयन्तीं मुखाब्जं
पायान्नश्चण्डिकेयं झझम झम झम जल्पमाना भ्रमन्ति टन् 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 टटन्टार्णव क्रटटमटमा नाटघण्टां वहन्ति स्वे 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 स्वारकारा टकटकितहसा नादसङ्घट्टभीमा लोलं मुण्डाग्रमाला लह लह हललः लोललोलाग्रवाच चरवन्ति चण्डमुण्डं मटमटमटिते चर्यशन्ति पुनातो वामे कर्णे मृगाङ्कं पलय परिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटा जोटके मुण्डमालं स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ति मम हरतु भयं भद्रदा भद्रकाली तैलाभ्यक्तैकवेणी त्रिपुमय विलसत् कर्णिकाक्रान्तकर्णां लौहेनैकेन कृत्वा चरणनलिनका मात्मनः पादशोभां दिग्वासारासभेन ग्रसितजगदिदं मायया कर्णपूरा वर्षिण्यातिप्रबद्धा ध्वजवितर्पभुजा सासि देवि त्वमेव सङ्ग्रामे हेति कृत्वा सरुधिरदशदैर्भ्यदभटानां शिरोभिर्मालामाबद्यमूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा दृष्टा भूतप्रभूतेः पृथुरजघना बद्धनागेन्द्रकाञ्ची शूलग्रव्यग्रहस्ता मधुरिधर सदा ताम्रनेत्रा निशायां दष्ट्रारौद्रे मुखेऽस्मिस्तव वसति जगद्देवि सर्वं क्षणार्धात् संसारस्यान्तकाले नररुधिवर्षा सम्प्लवे भूमधूम्रे काली कापालिकी सा शवशयनतरा योगिनी योगमुद्रा रक्तारुद्धिः सभास्था मरणभयहरा त्वं शिवा चण्डघण्टा धूमावत्यष्टकं पुण्यं सर्वापदविनिवारकं यः पठेत् साधको भक्त्या सिद्धिं विन्दति वाञ्छितां महापदि महाघोरे महारोगे महारणे शत्रुच्चाटे मारणादौ जन्तूनां मोहने तथा पठेत् स्तोत्रमिदं देवी सर्वत्र सिद्धिभाग् भवेत् देवदानवगन्धर्वा यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः दूराद्दूरतरं यान्ति किं पुनर्मानुषादयः स्तोत्रेणानेन देवेशि किं न सिद्ध्यति भूतले सर्वशान्तिर्भवेद्देवी ह्यन्ते निर्वाणतां व्रजे।